ओम सर्वेभ्यः श्रोतृभ्यः नमः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। गतपाठे प्रसंभ्यां जानुनोर्जुः इति सूत्रं पठितम्। तस्य सूत्रस्य क्रमशः प्रज्ञुः संज्ञुः इति उदाहरणद्वयं दृष्टम्। ततः ऊर्ध्वाद्विभाषा इति सूत्रं पठितम्। तस्य ऊर्ध्वज्ञुः ऊर्ध्वजानुः इति विकल्पेन उदाहरणद्वयं ज्ञातम्। ततः परं धनुषश्च इति सूत्रं पठितम्। अनेन तु अनङादेशः क्रियते धनुरन्तस्य बहुव्रीहेः। अतः द्विधन्वा शारङ्गधन्वा इति उदाहरणद्वयं दृष्टम्। ततः वा संज्ञायाम् इति सूत्रस्य शतधन्वा शतधनुः इति उदाहरणद्वयं दृष्टम्। ततः जायायानिङ् इत्यनेन सूत्रेण निङ् इति जायान्तस्य आदेशः पठितः बहुव्रीहौ। तत्र युवजानिः इति प्रयोगः साधितः। तत्प्रयोगसाधनाय लोपो व्योर्वलि इति अन्यदपि सूत्रं प्रकृते षष्ठाध्यायस्थं पठितम्। ततः अस्माभिः गन्धस्येदुत्पूतिसुसुरभिभ्यः इति इदं सूत्रम् आरब्धं वर्तते। उत्पूतिसुसुरभिभ्यः शब्देभ्यः परः यः गन्धशब्दः तस्य गन्धशब्दस्य इकारान्तः आदेशः भवति इति तस्य अर्थः अपि पठितः। उद्गन्धिः इति एकम् उदाहरणम् अस्माभिः तत्र साधितम्। इदानीम् अस्य सूत्रस्य अन्यानि उदाहरणानि सन्ति द्रष्टव्यानि। अग्रिमम् उदाहरणं तत्र भवति पूतिगन्धिः इति। तत्र इतः पूर्वम् उद्गन्धिः इति उदाहरणं साधितमेव। तस्य अर्थः नाम तदेव विग्रहः कृतः आसीत्। उद्गतः गन्धः यस्य नाम यस्य अतीव उत्कटः गन्धः भवति इति सः उद्गन्धिः भवति। अग्रिमम् उदाहरणं पूतिगन्धिः इति। व्याख्याता किं कथयति तत् पश्यन्तु। पूतिशब्दः असुरभौ नसुर्भिः असुरभिः अथवा अपभ्रंशस्सुरभिः असुरभिः। कथं विग्रहः? पूतिः गन्धः यस्य। पूति सु गन्धसु अनेकमन्यपदार्थे प्रातिपदिकसंज्ञा सुब्लुक् पूतिगन्ध इत्यवस्थायाम् तत्र गन्धस्येदुत्पूतिसुसुरभिभ्यः इत्यनेन सूत्रेण गन्धान्तस्य अस्य इकारान्तादेशः भवति। अतः पूतिगन्धि इति लभ्यते। नाम यस्य तत्र गन्धः समीचीनः न भवति। अगन्धः यस्य पदार्थस्य भवति अथवा दुष्टः गन्धः यस्य पदार्थस्य भवति अथवा गन्ध एव यस्य पदार्थस्य न भवति सः पदार्थः पूतिगन्धिः भवति इत्यर्थः। उत्पूति अग्रिमः शब्दः अस्ति सूत्रे सु इति।
सुशब्दात् परस्य गन्धशब्दस्य इत्वस्य उदाहरणं भवति सुगन्धिः। तत्र विग्रहः क्रियते। शोभनः गन्धः यस्य इति लौकिकविग्रहः, सुगन्धसु इति अलौकिकविग्रहः। पूर्वत्समासादिकं विधाय सुगन्ध इति लभ्यते। सुगन्ध इत्यस्मिन् शब्दे धकारोत्तरवर्ति अकारस्य इकारादेशः गन्धस्येदुत्पूतिसु इत्यादि सूत्रेण। अतः सुगन्धि इति शब्दात् सु सस्यऋत्वे विसर्गे सुगन्धिः इति भवति। ततः अग्रे शब्दः वर्तते सूत्रे सुरभि, अन्तिमः शब्दः। तस्य कः विग्रहः दर्शितः पश्यन्तु। सुरभिः गन्धः यस्य इति विग्रहः खलु। सुरभिः भवति तत्र सुगन्धस्य एव भेदविशेषः सुरभिः इति। प्रकृते उत्तमाय गन्धाय सुरभि इति शब्दः प्रयुक्तः वर्तते। अतः सुरभिः गन्धः नाम अत्युत्तमः गन्धः यस्य सः सुरभिगन्धः भवति। अतः अत्र सुरभिः गन्धः यस्य इति लौकिकविग्रहः, सुरभिषु गन्धसु इति अलौकिकविग्रहः। समासादिपूर्ववत् सुरभिगन्ध इति लभ्यते। सुरभिगन्ध इत्यत्र गन्धस्येदुत्पूत् सुसुरभिभ्यः इत्यनेन इकारान्तादेशः भवति। सुरभिगन्धि सु सस्यऋत्वे विसर्गे सुरभिगन्धिः इति प्रयोगः लभ्यते। कथयति अग्रे व्याख्याता किं कथयति। सर्वत्र वायुः इति विशेष्यम् नाम बहुव्रीहौ सम्पन्नानां येषां पदानां विशेषणरूपाणां सर्वेषाम् अपि वायुः इति विशेषणं गृहीतुं शक्यते। अथवा अन्यः यः कोऽपि पदार्थः यस्मिन् एते सन्ति सः पदार्थः अपि प्रकृते विशेषणत्वेन गृहीतुं शक्यः। परन्तु वायुः इति एकेन विशेषणेन अपि सर्वेषामपि उदाहरणानाम् अर्थस्पष्टता भवितुम् अर्हति। उद्गन्धिः वायुः, पूतिगन्धिः वायुः, सुगन्धिः वायुः, सुरभिगन्धिः वायुः इत्यादीनि उदाहरणानि भवितुम् अर्हन्ति विशेषणसहितानि इमानि। इदानीम् अत्र विशेषाय नियमाय किञ्चन वार्तिकं पठ्यमानं वर्तते। तद्वार्तिकम् इत्थं वर्तते। कथं गन्धस्येत्वे तदेकान्तग्रहणम् इति। गन्धस्य इति षष्ठी विभक्तेः एकवचनम् अस्ति। इत्वे इति सप्तमी विभक्तेः एकवचनम् अस्ति। ततः तदेकान्तग्रहणम् इति प्रथमा विभक्तेः एकवचनं वर्तते। तदेकान्तग्रहणम् इत्यस्य कथं विग्रहः कर्तव्यः इति चेत् विग्रहम् अपि दर्शयति, सूत्रार्थमपि करोति, उभयमपि साधयति व्याख्याता। पश्यन्तु व्याख्याने तदेकान्तग्रहणं नाम तस्य एकान्तः तदेकान्तः, तदेकान्तस्य ग्रहणं
तदेकान्तग्रहणम् एवं रीत्या विगृह्यते। तत्र पश्यन्तु वार्तिकार्थं तस्य नाम विशेष्यभूतद्रव्यस्य खलु नाम येषां विशेषणानाम् अथवा यस्य विशेषभूतद्रव्यस्य इमानि विशेषणानि भवन्ति कानि उद्गन्धिः पूतिगन्धिः सुगन्धिः सुरभिगन्धिः इत्यादीनि। अतः तस्य विशेषभूतद्रव्यस्य एकान्तः तस्य अर्थं करोति एकदेशः इव प्रतीयमानः इत्यर्थः। एवं खलु एकान्त इति शब्दस्य एकदेशः इति तत्र अर्थः क्रियते। खलु नाम उदादयः ये वर्तन्ते पठिताः सूत्रे तेभ्यः परस्य गन्धशब्दस्य अकारस्य स्थाने इकारादेशः तदा एव भविष्यति यदि गन्धाख्यः यः गुणविशेषः वर्तते सः यस्मिन् द्रव्ये वर्तते तस्मात् द्रव्यात् पृथक् न स्यात्, तस्य पृथक् प्रतीतिः न स्यात्, परन्तु तस्मिन् द्रव्ये एव तस्य विद्यमानता स्यात्। तद् उदाहरणेषु भवन्तः इतोपि स्फुटीकरिष्यन्ति। एवं खलु अतः एकान्त इत्यनेन एकदेश इत्यस्य ग्रहणं क्रियते। तत्र अग्रे उच्यते अत्र गन्धस्य गुणस्य द्रव्यैकदेशत्वं न युज्यते इत्याशङ्क्य एकान्त शब्दः एकदेश विभक्ते लाक्षणिकः इत्यत आह। नाम गन्धरूपः यः गुणः वर्तते गन्धस्य गुणस्य द्रव्यैकदेशत्वं न युज्यते। नाम द्रव्यस्य एकदेशत्वं न भवत्येव कस्य गन्धस्य कस्मिंश्चित् द्रव्यस्य एकस्मिन् एव देशे गुणः भवति इति एषा युक्तिः न युज्यते। गन्धः तु यस्मिन् पदार्थे भवति तस्मिन् पदार्थे सर्वत्र भवति खलु, अथवा यस्मिन् द्रव्ये भवति तस्मिन् द्रव्ये सर्वत्र विद्यमानः भवति सः गन्धः। अतः इत्याशङ्क्य एकान्त शब्दः एकदेश विभक्ते लाक्षणिकः इति। नाम एकदेश किं कथन एकदेशवत् अविभक्ते, नाम एकदेशवत् विभक्ते, क्षन्तव्यः विभक्तेन अविभक्ते, नाम एकदेशवत् अविभक्ते लाक्षणिकः इति। नाम अविभक्ते एव द्रव्ये तस्य विद्यमानता भवति कस्य तादृशस्य गन्धस्य। अस्याः पङ्क्तेः समन्वयनं भवन्तः उदाहरणानि पठित्वा पुनः कुर्वन्तु, तदा एषा पङ्क्तिः इतोपि स्पष्टतां यास्यति। इत्याह किमाह एकान्त एकदेश इव इति। नाम एकान्तः एकदेशः इव अविभागेन लक्ष्यमाणः इत्यर्थः। एवमुच्यते। सुगन्धिः तत्र उदाह्रियते सुगन्धिः पुष्पं सलिलञ्च कथयति अत्र गन्धस्य पुष्पात् सलिलाच्च द्रव्यात् पृथक् अलक्ष्यमाणत्वात् इति भावः। सुगन्धिपुष्पं सुगन्धिजलम् इति नपुंसकलिङ्गे तु सुगन्धि इत्येव भवति, कुतः सुप्रत्ययः आयाति तस्य लोपः भवति। एवं खलु
सुगन्धिपुष्पं सुगन्धिसलिलं। तर्हि प्रकृत उदाहरणे पश्यन्तु, गन्धस्य इत्वे तदेकान्तग्रहणम्। एकान्त नाम एकदेशे तस्य अविभक्तत्वं स्यात् इति। किमुक्तं नाम तस्य अर्थः कः उक्तः वार्तिकस्य? एकान्त मूले पश्यतु, एकान्त एकदेश इव अविभागेन लक्ष्यमाणः इत्यर्थः खलु। तर्हि प्रकृते यः गन्धः वर्तते सः गन्धः एकदेशे इव अविभागेन वर्तते। नाम पुष्पम् इति एकदेशः कश्चन वर्तते, तस्मिन् पुष्पे अविभागेन वर्तते, नाम अपार्थक्येन वर्तते, पृथगत्वं नास्ति। समग्रे अपि पुष्पे गन्धः अस्ति। एवमेव सलिलञ्च सुगन्धि सलिलञ्च सुगन्धिसलिलम्। प्रकृते अपि सलिलम् अर्थात् यज्जलं वर्तते, तस्मिन् जले सर्वत्रापि सुगन्धिः वर्तते। एकदेशः कः वर्तते? एकदेशरूपः वर्तते सलिलं जलं, तस्मिन् अविभागेन वर्तते। नाम सर्वस्मिन् अपि जले तत्र सुगन्धिः वर्तते। अतः यदा सः गन्धः तत्तद्द्रव्ये अविभागेन विद्यमानः भवति, तदा तत्र तदैव तत्र गन्धस्य यदुत्पत्ति सुसुरुभिभ्यः इत्यनेन सूत्रेण इकारान्तादेशः अवगन्तव्यः इति अर्थः अस्ति वार्तिकस्य। यदि तु तस्मिन् समग्रे अपि द्रव्ये अविभागेन न तिष्ठति अथवा विभागेन तिष्ठति यदि गन्धः, तदा तु इदम् इत्थं न भवति। तस्य किम् उदाहरणं तत्तु अग्रे वक्ष्यते, परन्तु तत्र नाम एकान्ते एकदेशे अविभागेन इव लक्ष्यमाणः यः गन्धः वर्तते तस्य इतोपि उदाहरणं दत्तं सुगन्धिर्वायुः इति। वायुः सुगन्धिः वर्तते कुतः? यतः सुगन्धिः वायुः इत्याख्ये द्रव्ये तत्र सुगन्धिः गन्धः यः वर्तते सः अविभागेन लक्ष्यते यदि, अथवा अविभागेन लक्ष्यमाणः एव वर्तते। नाम विभागः तत्र नास्ति, न वायोः कस्मिंश्चित् भागे एव गन्धः वर्तते अपरस्मिन् भागे गन्धः नास्ति इति नास्ति। समग्रे अपि वायौ तत्र गन्धः वर्तते, अतः एव तत्र इकारान्तादेशः भवति खलु। इदानीं तां पङ्क्तिं पूर्वं यदि पठिष्यन्ति, नाम वार्तिकार्थस्य करणात् पूर्वं या पङ्क्तिः व्याख्याता आरब्धा, किम् अत्र गन्धस्य गुणस्य द्रव्यैकदेशत्वं न युज्यते। नाम गन्धः यः वर्तते, गन्धरूपः यः गुणः वर्तते तस्य द्रव्यैकदेशत्वं न युज्यते। कस्मिंश्चित् द्रव्यस्य एकस्मिन् देशे एव गन्धः न भवति। यथा पुष्पम् एव स्वीकुर्वन्तु, अर्धे पुष्पे गन्धः भवति, अवशिष्टे पुष्पे गन्धः न भवति इति न भवति खलु। इत्याशङ्क्य एकान्तशब्दः एकदेशवत् अविभक्तः एकदेशवत् अविभक्ते लाक्षणिकः। अतः प्रकृते एकान्त शब्दस्य भवन्तः कमर्थम् अवगच्छेयुः इति चेत् एकदेशवत् अविभक्ते लाक्षणिकः भवति। नाम एकदेशरूपः कश्चन तत्र किमपि तत्र पुष्पं वा सलिलं वा वायुः वा इत्यादि गृह्यते, तत्र अविभक्तार्थे नाम तत्र अविभागत्वेन इति अर्थं कथयितुम् एकान्तशब्दः सूत्रे वार्तिके लाक्षणिकः वर्तते। यद्यपि एकान्तशब्दस्य रहः इत्यपि अर्थः वर्तते, नाम यत्र अन्यः कोऽपि न भवति, शान्तता भवति, तत्र एकस्य एव उपस्थितिः यत्र भवति,
तादृशस्थानविशेषः अपि एकान्तशब्देन व्यवह्रियते। परन्तु प्रकृते तु तत्र एकदेशे अविभागेन लक्ष्यमाणः इति अर्थस्फोरकः एकान्तशब्दः भवति इत्यर्थः। अतः हे उक्तवान् नाम सुगन्धि पुष्पं सलिलं च इत्यत्र गन्धस्य पुष्पात् सलिलाच्च द्रव्यात् पृथक् अलक्ष्यमाणत्वादिति भावः। नाम पृथक् नास्ति अत्र गन्धः, अतः एव प्रकृते इत्थं भवति क्व सुगन्धी इत्यत्र। सुगन्धिर्वायुः, अत्रापि वायौ विद्यमानः यः गन्धः वर्तते सः पृथक् नास्ति। पृथक् नाम समग्रे अपि वायौ वर्तते, अतः तत्र इत्थं भवति। एवञ्च वार्तिकस्य आहत्य अर्थः अस्माभिः अयं ज्ञातः अथवा अयं ज्ञातव्यः यत् इत्त्वविधानं तदा एव गन्धस्य इत्त्वे एवं रीत्या खलु वार्तिकम् आरब्धम्। गन्धस्य इत्त्वे तदेकान्तग्रहणम्। नाम गन्धस्य इत्त्वे यदि विशेष्य पदार्थे नाम गन्धस्य इत्त्वं तदैव सम्भविष्यति, तदैव इत्त्वं वक्तव्यं यदि विशेष्य पदार्थे अविभागेन नाम अपृथक्त्वेन सः गन्धः विद्यमानः भवति। समीचीनम्। यत्र तु अयं गन्धः विशेष्याख्ये द्रव्ये विभागेन भवति अथवा विशेषाख्ये द्रव्ये अस्य पुष्पं सुगन्धि सलिलं सुगन्धि इत्यादिवत् अविभागेन विद्यमानता न भवति कस्य गन्धस्य, तत्र तु इत्थं न भवति। तर्हि तादृशं किम् उदाहरणं स्यात् इति चेत् तद् उदाहरणम् अग्रे कथयति। किं कथयति? नेह कथयति। अत्र न इह अर्थात् अत्र, न अर्थात् न निषेधः। नेह उच्यते उदाहरणं। सुशोभनाः, सु अर्थात् शोभनाः अथवा शोभना इत्यस्मिन् अर्थे सु इति प्रयुक्तम् इत्यर्थः। सु अर्थात् शोभनाः गन्धाः, गन्धः अर्थात् द्रव्याणि अस्य सुगन्धः आपणः इति। पश्यन्तु, प्रकृते आपणः यः वर्तते सः सुगन्धः एव भवति, सुगन्धी न भवति। एवं किल? कुतः? यतः आपणे सः गन्धः अविभागेन न लक्ष्यते, विभागेन लक्ष्यते। तत् कथं लक्ष्यते तत् पश्यन्तु। कथयति व्याख्याता। सु इत्यस्य व्याख्यानं शोभनाः इति नाम मूले इत्यर्थः। गन्धाः इति कोऽर्थः? गन्धाः इत्यस्य गन्धवन्तः इत्यर्थः। गन्धः येषां वर्तते अथवा गन्धः येषु अस्ति इति गन्धवन्तः। तत्र गन्धशब्दात् मतुप् प्रत्ययः भवति। तत्र कथयति गुणवचनेभ्यो मतुपो लुगिष्टः इति लुकु इति। नाम गुणवचनेभ्यः मतुपः लुक् भवति, अतः तस्य लुक् उच्यमानः वर्तते। परन्तु तदेव अतएव तत्र मतुप् न श्रूयते। क्व? गन्धाः इत्यत्र वस्तुतः तस्य अर्थः कः? गन्धवन्तः इत्यर्थः, नाम गन्धेन युक्ताः इति अर्थः। गन्धः येषु सन्ति इति गन्धाः इति। सुशोभनाः गन्धाः यस्य आपणस्य सः आपणः सुगन्धः आपणः इति खलु? कथयति
तर्हि मतुप् आयाति प्रकृते गन्धशब्दात् तस्य लुक् भवति, गन्धशब्द एव अवशिष्यते इत्यर्थः। वस्तुतः अर्थः तस्य कः? गन्धवन्तः इति। तत्र कथयति द्रव्याणीति, सुशोभनाः गन्धाः यस्य, तत्र कथयति द्रव्याणीति चन्दनादीनि इत्यर्थः। आपणे बहूनि द्रव्याणि भवन्ति, चन्दनं भवति, कर्पूरादीनि तत्र द्रव्याणि भवन्ति, धान्यानि भवन्ति, घृतादयः अन्येपि पदार्थाः तत्र भवन्ति। अतः तानि द्रव्याणि इत्यनेन अवगन्तव्यानि। कथयति गन्धा इत्यस्य विशेष्यम् एतत् किम्? द्रव्याणि, गन्धाः द्रव्याणि, गन्धाः इत्यस्य द्रव्याणि इति विशेष्यं वर्तते। विशेषणं तु किम्? गन्धाः इति। तर्हि तत्र कथयति कथं तत्र गन्धाः इत्यत्र विशेषणस्य पुंलिङ्गत्वं श्रूयते। द्रव्याणि इति तु विशेषणं नपुंसकलिङ्गे वर्तते, गन्धाः इति पुंलिङ्गे वर्तते। कथमिदम् इति चेत् कथयति गन्धशब्दस्य नपुंसकद्रव्यविशेषणत्वेऽपि नियतलिङ्गत्वात् पुंस्त्वं युज्यते। कानिचन विशेषणानि नित्यलिङ्गानि भवन्ति, नियतलिङ्गानि भवन्ति, अथवा केचन शब्दाः नियतलिङ्गत्वमेव भजन्ते। ते शब्दाः कदापि विशेष्यपदं कस्मिंश्चित् वा लिङ्गे भवति तस्य लिङ्गं न गृह्णन्ति, स्वकीयमेव तेषां लिङ्गं भवति। यथा रामः मित्रं, सीता दाराः इत्यादिषु, तद्वत् प्रकृतेऽपि द्रव्याणि गन्धाः इत्येव। अतः गन्धशब्दस्य नपुंसकद्रव्यविशेषणत्वेऽपि नियतलिङ्गत्वात् पुंस्त्वं युज्यते। अस्तु, अग्रे कथयति, किं कथयति? गन्धस्य सौरभे नृत्ये गन्धके गर्वलेशयोः स एव द्रव्यवचनो बहुत्वे पुंसि च स्मृतः। गन्धस्तु सौरभे नृत्ये गन्धके गर्वलेशयोः स एव द्रव्यवचनः बहुत्वे पुंसि च स्मृतः। पुंलिङ्गे भवति, बहुत्वे बहुवचनत्वे प्रयोक्तव्ये इति कोशात्। कोशः तत्र प्रामाण्यरूपः भवति प्रकृते गन्धशब्दस्य नपुंसकस्य विशेषणत्वेऽपि पुंलिङ्गत्वे। समीचीनम्। अस्तु, कथयति अग्रे सुगन्धः आपणः इति। किं कथयति अग्रे पश्यतु। अत्र गन्धशब्दवाच्यानां चन्दनादिद्रव्याणां विशेष्यभूतापणापेक्षया पृथक् लक्ष्यमाणत्वात् इत्थन्नेति भावः इति। गन्धशब्दवाच्यानि यानि अत्र चन्दनादीनि द्रव्याणि वर्तन्ते, तानि द्रव्याणि विशेष्यभूत आपणापेक्षया खलु। तेषां द्रव्याणाम् अपि तत्र विशेष्यभूतं नाम मुख्यः तत्र कः वर्तते? आपणः वर्तते। आपणापेक्षया पृथक्त्वं तेषां वर्तते, तेषां द्रव्याणाम्। अतः पृथक् लक्ष्यमाणत्वात् इत्थन्न भवति खलु। गन्धाः नाम सुशोभनाः गन्धाः यस्य आपणस्य, सः आपणः सुगन्धः आपणः एव भवति, एवं खलु। सुगन्धि आपणः न भवति। कुतः? यतः यथा पुष्पं सुगन्धि, सलिलं सुगन्धि, अथवा वायुः सुगन्धि इत्यादौ यथा गन्धः तत्तद्द्रव्ये अविभागेन विद्यमानः भवति, तद्वत् नाम पुष्पसलिलवायुवादिषु द्रव्येषु अविभागेन गन्धः वर्तते,
तद्वद प्रकृते अपि यः गन्धः वर्तते, प्रकृते यः गन्धः वर्तते, प्रकृते नाम सुगन्धः आपणः इत्यत्र यः गन्धः वर्तते सः गन्धः आपणे अविभागेन नास्ति इति। परन्तु आपणात् वर्तन्ते पृथक् यानि द्रव्याणि चन्दनादीनि, तेषु सः गन्धः पृथक् पृथक् रूपेण वर्तते। चन्दने एकः गन्धः वर्तते, पार्श्वे एव स्थापिते तत्र कस्मिंश्चित् धान्यविशेषे अन्यः गन्धः वर्तते, घृते कश्चन अन्यः गन्धः वर्तते, एवं खलु। एवमेव तत्र अनेकः पदार्थः भवति, तस्मिन् सर्वस्मिन् अपि अनेकस्मिन् पदार्थे भिन्नः भिन्नः गन्धः वर्तते। ते च पदार्थाः चन्दनादिद्रव्यरूपाः आपणात् पार्थक्यं भजन्ते, एवं खलु। अतः तेषां पदार्थानाम् अयं गन्धः न तु वस्तुतः आपणस्य गन्धः। तेषां पदार्थानां कारणेन आपणः तत्र गन्धवान् अस्ति इति भाति, गन्धयुक्तः वर्तते इति भाति। वस्तुतः सः गन्धः तस्मिन् आपणे अविभागेन नास्ति। आम्, तस्मिन् आपणे विद्यमानः यः अन्यः पदार्थः, पृथक् पृथक् यः पदार्थः वर्तते, तत्र अविभागेन सः गन्धः तिष्ठेत नाम, तदा तु तत्तत् पदार्थम् आश्रित्य इत्थं भविष्यत्येव। यथा सुगन्धिचन्दनं, सुगन्धिघृतं, सुगन्धिः गोधूमः, सुगन्धि वस्त्रम्, एवं रीत्या तत् भवितुमर्हति। परन्तु आपणे अविभागेन अयं गन्धः न तिष्ठति इति। तानि द्रव्याणि तथा बहिः कुर्वन्तु, निष्कासयन्तु, तर्हि आपणः किं गन्धवान् भवितुमर्हति वा? न भवितुमर्हति। अतः एव तत्र अविभागेन लक्ष्यमाणः गन्धः नास्ति कस्मिन् आपणे इति कृत्वा इत्त्वम् अपि न भवति। तदेव उच्यते ग्रन्थ व्याख्यात्रा अत्र गन्ध शब्दवाच्यानां चन्दनाद्रव्याणां विशेष्यभूतापणापेक्षया पृथक् लक्ष्यमाणत्वं वर्तते। अतः पृथक् लक्ष्यमाणत्वात् इत्त्वम् अपि न भवति, एवं खलु। अतः सुगन्धः आपणः इत्येव वक्तव्यं। शोभनाः गन्धाः यस्य आपणस्य सः सुगन्धः आपणः, न तु सुगन्धि आपणः इति। अतः इमानि यानि उदाहरणानि अस्माभिः पूर्वम् उदाहृतानि कानि? उद्गन्धिः, पूतिगन्धिः, सुगन्धिः, सुरभिगन्धिः, इमानि सर्वाणि अपि उदाहरणानि तदैव भवन्ति यदा तत्र कस्मिंश्चित् द्रव्ये गन्धस्य अविभागेन विद्यमानता भवति। यदि विभागेन विद्यमानता भवति यथा आपणादिषु, तर्हि तु इदम् इत्त्वम् एव न भवति। अतः तत्र इत्त्वरहितः एव प्रयोगः उच्यते सुगन्धः इति, एवं खलु। तर्हि एतावान् विशेषः एतत् सूत्रगतः वर्तते गन्धस्येदुत्पूतिषु सुरभिभ्यः इति। भवतु, वयम् इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति एवं, किम्? अल्पाख्यायाम् इति। अल्पाख्यायाम् इत्यत्र सप्तमी विभक्तेः एकवचनं भवति, एकमेव पदं सूत्रे वर्तते। विग्रहः तस्य ज्ञातव्यः। अल्पस्य आख्या अल्पाख्या, तस्याम् अल्पाख्यायाम् इति। गतसूत्रात् गन्धस्येत् अर्थात् गन्धस्य इति अनुवर्तते। बहुव्रीहौ समासान्ताः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च।
इत्येते प्रकृते लभ्यन्ते अधिकारवशात् अनुवर्तनवशात् वा। तत्र साक्षात् उदाहरति कः ग्रन्थकारः। सूत्रस्य अर्थः तु द्रष्टव्यः, तदर्थं व्याख्या द्रष्टव्या। किं कथयति? अल्पवचने सति गन्धशब्दस्य इकारः अन्तादेशः स्यात् बहुव्रीहौ इत्यर्थः। एवं खलु? सूत्रार्थः सम्यक् अवगतः किल? अल्पाख्या इत्युक्तं तत्र अल्पाख्यायां गम्यमानायाम् एवमेव अल्पवचने सति गन्धस्य इकारान्तादेशः भवति। नाम अल्पाख्या यदा विवक्षिता भवति, अल्पं नाम न्यूनं, न्यूनाख्या यदा विवक्षिता भवति तदा अपि तत्र गन्धशब्दस्य इत्वार्थः भवति। नाम अल्पार्थे यदा गन्धशब्दः प्रयुज्यते तदा अपि तस्य गन्धशब्दस्य इकारान्तादेशः भवति इत्यर्थः। कथयति लेश इति गन्धस्य विवरणं क्व मूले किमुक्तं? सूपस्य गन्धः अर्थात् लेशः अर्थात् अल्पत्वम् इत्यर्थः। लेशो नाम अल्पः, अल्पत्वम्। यस्मिन् तत् सूपगन्धि भोजनम् इति। अग्रे कथयति व्याख्याता किं कथयति? सूपस्य गन्धः यस्मिन् इत्येव विग्रहः। सूपस्य गन्धः यस्मिन् इति विग्रहः भवति। नाम तादृशं भोजनं यस्मिन् अल्पः सूपः अस्ति। अल्पार्थे च प्रकृते कः शब्दः प्रयुक्तः? गन्धशब्दः। गन्धशब्दः अल्पार्थे अपि प्रयुज्यते। गन्धशब्दस्य अल्पार्थे प्रामाण्यं मूले स्वयमेव दास्यति ग्रन्थकारः। अतः सूपस्य गन्धः यस्मिन् भोजने सः तत् सूपगन्धी भोजनं। नाम सूपस्य लेशः अल्पता वर्तते यस्मिन् भोजने इति। एवमेव अग्रिमम् उदाहरणं दत्तं घृतगन्धी इति। घृतस्य गन्धः लेशः यस्मिन् इति तस्य विग्रहः द्रष्टव्यः। घृतस्य लेशः यस्मिन् भोजने तद् भोजनं घृतगन्धी। प्रकृतेऽपि गन्धशब्दः यः वर्तते सः अल्पार्थे प्रयुक्तः वर्तते। अतः तत्र अल्पार्थे गन्धशब्दस्य इत्वं भवति। अतः घृतगन्धि भोजनम्। यत्र किञ्चिदिव अल्पमेव घृतं यत्र यस्मिन् भोजने वर्तते। एवं खलु? व्याख्याता किं कथयति अग्रे पश्यन्तु। गन्धशब्दस्य अल्पवाचित्वे प्रमाणमाह। किं प्रमाणं? मूले पश्यन्तु। गन्धो गन्धक आमोदे लेशे सम्बन्धगर्वयोः। एवं खलु? गन्धः इति शब्दः, गन्धकः इति च शब्दः आमोदार्थे, लेशार्थे, सम्बन्धार्थे, गर्वार्थे च एतेषु विभिन्नेषु अर्थेषु उपयुज्यते इति विश्वकोशकारः एवं रीत्या कथयति इत्यर्थः। अतः लेशार्थेऽपि गन्धशब्दः वर्तते अल्पार्थे। अतः तादृश अल्पाख्यायाम् इत्वं भवति गन्धशब्दस्य। समीचीनम् इति एतावान् विषयः अस्मिन् सूत्रे वर्तते। ततः अग्रिमं सूत्रं भवति। वयम् अग्रिमं सूत्रम् इदानीं पश्यामः। अस्मिन् सूत्रे एतावान् एव विशेषः आसीत्। सूत्रं वर्तते उपमानाच्च इति। द्विपदात्मकं सूत्रम्
उपमानात् पंचमी विभक्तेः एकवचनं वर्तते। च इति औव्ययपदं वर्तते। गन्धस्य इत् इत्यनयोः द्वयोः अनुवर्तनम् अत्र वर्तते। बहुव्रीहौ समासान्ताः इत्यादयः अधिकाराः अनुवृत्तयश्च पूर्ववत् अत्रापि वर्तन्ते। एवं किल? ग्रन्थकारेण तु साक्षात् उदाहरणमेव दीयमानं वर्तते। अस्माभिः अस्य सूत्रार्थः द्रष्टव्यः। अनुवृत्तिः अस्माभिः गृहीता, अतः सूत्रार्थं कर्तुम् अवगन्तुं वा क्लेशो नास्ति। कथयति व्याख्याता। किं कथयति? उपमानवाचि पूर्वपदात्, नाम पूर्वपदं कीदृशमपेक्षितम्? उपमानवाचकम् अपेक्षितम्। उपमान उपमेययोः च व्यत्यासः अथवा उपमेयः कः, उपमानं किम् इति अस्माभिः बहुधा पूर्वं विचारितं वर्तते। तद्भवन्तः जानन्ति एव। उपमानानि सामान्यवचनैः इत्यादिषु वा अन्यत्र वा। अतः कथयति उपमानवाचि पूर्वपदात् परस्यापि गन्धशब्दस्य इकारान्तादेशः स्यात् बहुव्रीहौ इत्यर्थः। एवं खलु? तत्र उदाह्रियते। किमुदाह्रियते? पद्मस्य इव, मूले पश्यन्तु, पद्मस्य इव गन्धः अस्य पद्मगन्धिः। पद्मस्य तत्र विग्रहः एवं कृतः खलु? वस्तुतः विग्रहः तत्र कथं कर्तव्यः तद् व्याख्याता कथयन्नस्ति। पद्मगन्ध इव गन्धः यस्य इति विग्रहः। तत्र तु मूले तु संक्षेपेण विग्रहः उक्तः। वस्तुतः विग्रहः तत्र एवं पद्मगन्ध इव गन्धः यस्य इति विग्रहः। तत्र पद्मपदं पद्मसम्बन्धि गन्धसदृशे लाक्षणिकम्। पद्म यद् उपयुज्यमानं वर्तते तद् पद्मसम्बन्धि गन्धसदृशे, पद्मस्य यः गन्धः वर्तते तत्सदृशे लाक्षणिकत्वं, लक्षणया प्रकृते व्यवह्रियमाणं वर्तते इत्यर्थः। अतएव पद्मगन्धिः इत्युच्यते। पद्मम् एव साक्षात् गन्धः न भवति खलु? अतः पद्म इव गन्धः यस्य सः पद्मगन्धी इत्युच्यते। अयम् अर्थः लक्षणया प्रकृते स्वीक्रियते इत्यर्थः। एवं खलु? अतः समासः उच्यते। विग्रहः कृतः कः? पद्मगन्ध इव गन्धः यस्य। अलौकिकविग्रहः कथं? पद्मगन्धसु गन्धसु, प्रातिपदिकसंज्ञा सुबलुक् पद्मगन्धगन्ध इति आयाति। ततः वार्तिकम् अस्माभिः पठितं। कुत्र? उष्ट्रमुखः इत्यत्र। उष्ट्रमुखमेव मुखं यस्य। तत्र वार्तिकं पठितमासीत्। तत् स्मारयन्नस्ति व्याख्याता। किं? सप्तम्युपमानपूर्वपदस्य उत्तरपदलोपश्च। एवं रीत्या खलु वार्तिकं पठितमासीत्। तदेव सप्तम्युपमानपूर्वपदस्योत्तरपदलोपश्च। तेन प्रकृते उपमानपूर्वपदत्वं प्रकृते अस्ति खलु? अतः तस्य उत्तरपदलोपः अपि भवति, समासोऽपि भवति। उपमानपूर्वपदत्वं, उपमानरूपं पूर्वपदं वर्तते पद्म, तस्य उत्तरपदं वर्तते गन्ध, अतः तस्य लोपः भवति। अतः पद्मगन्ध इत्येव अवशिष्यते, उष्ट्रमुख इत्यादिवत्। एवं खलु? अतः तत्र पद्मगन्ध इत्यवस्थायां तत्र उपमानाच्च इत्यनेन सूत्रेण इत्थं पद्मगन्धि इति रूपं सिद्ध्यति। अतः एवमेव अन्यानि अपि उदाहरणानि भवितुम् अर्हन्ति। पद्मगन्धि, चम्पकगन्धि
गोधूमगन्धी, घृतगन्धी, घृतगन्धी इत्यादीनि यद्यपि अल्पाख्यायामपि सिद्ध्यन्ति, परन्तु प्रकृते अत्र उपमानवाचकत्वेन पद्म स्वीकृत्य न गन्ध इव न तदेव घृतस्य इव गन्धः यस्य पदार्थस्य सः घृतगन्धिः अपि भवितुम् अर्हति। एवं रीत्या प्रसंगानुसारम् अस्माभिः भिन्नानि भिन्नानि उदाहरणानि अत्र द्रष्टुं शक्यन्ते इत्यर्थः। तत्र तदेव पर्यायवाचकाः शब्दाः अपि गृहीतुं शक्यन्ते। उत्पलगन्धी, करीषगन्धिः, क्वचित् पुरीषगन्धिः इत्यपि भवितुम् अर्हति। कस्यचित् पदार्थस्य गन्धः पुरीषवत् यदि अस्ति, पुरीषो नाम मलम्, अतः कथञ्चित् प्रसन्दर्भानुसारम् अस्माभिः प्रयोगाः कर्तुं शक्यन्ते। पुस्तकस्थम् एव उदाहरणं ग्राह्यम् इति नास्ति अपेक्षितम्। अपि च अध्येतृभिः अवश्यं रिक्ते काले उपविश्य पुस्तकेतर उदाहरणानि नूनमेव बुद्धौ चिन्तनीयानि। तेन व्यवहारपथे तानि आरूढानि भवन्ति, अस्माकं च विषयदार्ढ्यं च जायते। भवतु, अग्रिमं सूत्रं वयम् इदानीं प्रविशन्तः स्मः। अग्रिमं सूत्रम् इत्थं भवति: पादस्य लोपो हस्त्यादिभ्यः इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। पादस्य इति एकं पदं वर्तते, षष्ठी विभक्तेः एकवचनं भवति। लोपः इति विधीयमानं प्रथमान्तं वर्तते। अहस्त्यादिभ्यः इति पंचमी विभक्तेः बहुवचनं वर्तते। हस्ति आदिर्येषां ते हस्त्यादयः, न हस्त्यादयः अहस्त्यादयः तेभ्यः अहस्त्यादिभ्यः इति पंचमी विभक्तेः बहुवचनं वर्तते। उपमानाच्च इति गतसूत्रात् उपमानात् इति अनुवर्तते। बहुव्रीहौ समासान्ताः तत्थिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादि सर्वं प्रकृते लभ्यते। एवं खलु? अतः सूत्रार्थः इदानीं द्रष्टव्यः। व्याख्याता किं कथयन्नस्ति तदादौ पश्यामः। अहस्त्यादिभ्यः इति छेदः स तु अस्माभिः दृष्ट एव। उपमानात् इत्यनुवर्तते। उपमानात् इत्यस्य अनुवर्तनं वर्तते। तदिपि उक्तमेव। तदाह किमाह सूत्रार्थमाह कथमाह तत्पश्यन्तु। हस्त्यादिवर्जितात् उपमानात् परस्य पादशब्दस्य लोपः स्यात् समासान्तः बहुव्रीहौ। एवं किल? नाम उपमानवाचकं पदं तादृशम् अपेक्षितं पूर्वपदत्वेन यः हस्त्यादिषु नान्तर्भवेत्। येन हस्त्यादयः के सन्ति शब्दाः तदर्थम् एकवारम् अस्माभिः गणपाठः शक्यते द्रष्टुम्। अतः क्षणमेकम् अहं गणपाठम् उद्घाटयन्नस्मि, गणपाठं पश्यन्नस्मि। तत्र पञ्चमाध्यायस्य अन्ते खलु भवति अयं विषयः। श्रूयतां तर्हि। अहस्त्यादिगणं न हस्त्यादिगणं श्रूयतां। गणस्तु हस्त्यादिगणः। तत्र निषेधः उक्तः, सः भिन्नः विषयः। निषेधः नाम अहस्त्यादिभ्यः इति सूत्रेण कस्यचित् विधेः निषेधः उक्तः, सः भिन्नः विषयः। तर्हि एवं तत्र शब्दाः भवन्ति। हस्तिन्
कुद्दाल अग्रे भवति अश्व कशिका कुरुता कटोल कटोलक गंडोल गंडोलक कंडोल कंडोलक अज कपोत जाल गंड महेला दासी गणिका कुसूल एते इति हस्त्यादिः एते शब्दाः हस्त्यादिगणे अन्तर्भवन्ति। समीचीनम्। अस्माकं परिपाटी वर्तते यत्र यत्र गणः उपस्थितः भवति तत्र तत्र वयं तद्गणस्य सर्वान् अपि शब्दान् पश्यामः। लाभाय भवति इतोपि विषयः स्फुटतया अवगम्यते। आयान्तु तर्हि सूत्रार्थं प्रति किमुक्तम् पूर्वपदम् उपमानवाचकम् अपेक्षितम् परन्तु तद् उपमानवाचकं पदम् हस्त्यादिगणपठितं न स्यात् अहस्त्यादिभ्यः इति निषेधात्। अतः तादृशात् उपमानात् परः यः पादशब्दः तस्य पादशब्दस्य लोपः भवति। अयं च लोपः समासान्तः किञ्च बहुव्रीहौ बहुव्रीहि समासस्य अयं लोपविषयः भवति इत्यर्थः। समीचीनम्। व्याख्याता किं कथयति अग्रे तदाह सूत्रार्थः उक्तः ततः अग्रे कश्चन विचारः ह्यः अपि अस्माभिः सः विचारः कृतः वर्तते गन्धस्येदुत्पूति सुसुरुभिभ्यः इत्यत्र। अतः तस्य विचारस्य अवगमनाय भवतां क्लेशो न स्यात् इति अहं भावयामि। किमुच्यते आदेः परस्य इत्यप्रवृत्तये आह परस्य यद्विहितं तत् तस्य आदेर्बोध्यम् इति आदेः परस्य इति कथयति। अतः प्रकृतेऽपि परस्य एव विधानं विहितं वर्तते। केन? पादस्य लोपो हस्त्यादिभ्यः नाम उपमानात् हस्त्यादिवर्जितात् परस्य पादशब्दस्य लोपः इत्युच्यते। तर्हि तु परस्य यद्विहितं तत्तस्य आदेः भवतु इति यदि अर्थः स्वीक्रियेत तर्हि तु आदेः परस्य इत्यनेन सूत्रेण पाद इति शब्दस्य आद्यः यः वर्णः वर्तते पु इति तस्य लोपः स्यात्। तर्हि किम् अवशिष्येत? आद इति आत् इति अवशिष्येत। तर्हि रूपम् अस्माभिः निर्मातव्यं वर्तते अग्रे व्याघ्रपात् तन्न सिद्धेत परन्तु रूपं किमागच्छेत् तर्हि व्याघ्रात् इति अनिष्टः प्रयोगः स्यात्। तन्मा भूत् इति चेत् युक्त्या आदेः परस्य इति परिभाषा वार्यते। किम् इति अप्रवृत्तये आह किमाह समासान्तः लोपः आदेशः खलु एवमेव गन्धस्येदुत्पूति सुसुरुभिभ्यः इति आदेशः खलु। तर्हि किमर्थं समासान्तप्रकरणे तस्य पाठः कृतः? समासान्त बहिः गत्वा क्वचित् इमे आदेशाः पठितुं न शक्यन्ते स्म वा चेत् तत्र प्रयोजनम् अस्ति। आदेः परस्य इति परिभाषायाः वादः यथा स्यात् अन्यानि अपि भवितुमर्हन्ति प्रयोजनानि। यद् शब्दान् वाख्यानम् इति तु अस्ति एव परन्तु आदेः परस्य इत्याद्यनिष्टप्राप्तेः प्रकृते अपेक्षा नास्ति इति कृत्वा समासान्ते इमे आदेशाः उक्ताः वर्तन्ते। यत्र प्रत्ययाः क्वचित् उक्ताः तत्र इमे आदेशाः अपि उक्ताः वर्तन्ते। अतीव सूक्ष्मं चिन्तनं कृत्वा सूत्रकारेण इत्यर्थः। किं कथयति अग्रे? शैशिकस्य कपः निवृत्त्यर्थमपि लोपस्य समासान्तत्वम्। एकं प्रयोजनं तु आदेः परस्य इत्यस्य निवृत्तिः। अपरं प्रयोजनं शैशिकः कप् पठिष्यते अस्माभिः अचिरेण एव शेषाद्विभाषा इत्यनेन। सः कप् असमासान्तेभ्यः भवति। नाम येभ्यः शब्देभ्यः समासान्तस्य कस्यचित् विधेः प्रवृत्तिरेव न अस्ति अथवा येभ्यः बहुव्रीहौ निष्पन्नेभ्यः शब्देभ्यः समासान्तविधिः यः कोऽपि न उक्तः तस्मात् विकल्पेन कप् भवति। शैशिकस्य कपः
विधानं तत्र भवति। यदि तु समासान्त विधिः कृतः भवति तर्हि तु कप् न भवति। तत्सर्वम् अचिरेण एव वयं पठिष्यामः। पूर्वं चापि अस्माभिः अयं विचारः कृतः आसीत् इति भवन्तः स्मरेयुः। क्व कृतः आसीत् स्मरन्ति? तत्र नैन्दुःसुभ्यो हरिसख्योरन्यतरस्याम् अहलः अहलिः। नाम हलशब्देन हरिशब्देन च उभयोः सिद्धिः भवति। किमर्थं हरिशब्दः पठनीयः पार्थक्येन तत्र चेत् तत्र उक्तम्। समासान्तत्वम् आयाति भोः। समासान्तत्वे सति तत्र अच समासान्तत्वे सति तत्र अहल इत्यस्मात् शब्दात् शैशिकः कप् न भवति इति तत्र पठितम् आसीत्। अत्र च पुनः तस्य विचारः कृतः। स्पष्टस्तु अचिरेण उरः प्रभृतिभ्यः कप् इति सूत्रस्य पठनानन्तरं शेषाद् विभाषा इति सूत्रं यदा पठिष्यामः तदा अयं विषयः स्पष्टः भवति। अपेक्षितं चेत् तर्हि तत्रत्यं विषयं पठित्वा पुनः एतत् स्थलद्वयं भवन्तः चिन्तयितुं शक्नुवन्ति। हरिसख्योरन्यतरस्याम् इत्यत्र प्रकृते च पादस्य लोपो हस्त्यादिभ्यः इत्यत्र च। अपि च अस्याः पङ्क्तेः इतोपि पुनः स्पष्टीकरणं भवन्तः कर्तुं शक्नुवन्ति। अधुनैव स्पष्टश्चेत् तर्हि तु क्लेशः एव नास्ति। समीचीनम् भवतु। अग्रे कथयति अन्यथा अनुक्तसमासान्तत्वात् कप् प्रसज्येत। अयं विषयः उक्तः। अग्रे आयान्तु किं कथयति। ननु अभावात्मकस्य लोपस्य कथं समासान्तावयवत्वम् इत्यतः। लोपः विधीयते भो भवता। लोपस्य किम् अस्तित्वम्? लोपात् परं तु तत्र अदर्शनमेव उपस्थितिरेव नास्ति। तथा चेत् समासान्तत्वं कथम्? अभावात्मकस्य लोपस्य लोपः नाम कश्चन अभावः, वर्णस्य अभावः अथवा अदर्शनम्। अतः समासान्तत्वं समासान्तावयवत्वं कथं तस्य कस्य लोपस्य न दृश्यते, न तत्र अस्ति। अतः समासान्तावयवत्वं कथम् इत्याशङ्कां पुरस्कृत्य कथयति। किम् आह स्थानिद्वारेण अयं समासान्तः भोः। लोपः क्रियते। यस्य लोपः क्रियते सः स्थानी प्रकृते गृह्यते। अतः स्थानिद्वारेण स्थानि माध्यमेन प्रकृते समासान्तत्वं ज्ञेयम् इत्यर्थः। एवं खलु। अतः प्रकृते समासान्त विधानं नाम लोपः अस्ति, तस्य अभावः अस्ति। अतः अभावे सति तत्र समासान्तता एव समासान्त विधित्वम् एव न सम्पद्यते इति तु न शङ्कनीयम्। तस्मिन् लोपे तद् स्थानिनः तत्र सत्त्वात् समासान्त विधित्वम् अस्य गमनीयम् इत्यर्थः। एवं खलु। अयं प्रकृते विशेषः वर्तते। अस्तु, ततः अग्रे गच्छामः। फलितार्थकथनमिदं किं व्याघ्रस्येवेति उदाह्रियमाणं वर्तते। व्याघ्रस्य इव पादौ अस्य व्याघ्रपात्। कथं वस्तुतः विग्रहः कथं तत्र व्याघ्रपादौ इव पादौ यस्य इति विग्रहः। मूले तु सामान्येन लाघवेन विग्रहः उक्तः। वस्तुतः विग्रहः कथं व्याघ्रपादौ इव पादौ यस्य अथवा अस्य सः व्याघ्रपात् इति भवति। तर्हि कः अलौकिकविग्रहः? व्याघ्रपाद औ पाद औ इति अलौकिकविग्रहः। सप्तम्युपमानपूर्वपदस्योत्तरपदलोपश्च इत्यनेन वार्तिकेन समासः उत्तरपदलोपश्च उपमानपूर्वपदस्य उत्तरपदलोपः।
अतः व्याघ्रपाद पाद इत्यवस्थायां व्याघ्र इति शब्दात् परः यः पाद इति शब्दः वर्तते अथवा पाद इति यत् पदं वर्तते तस्य लोपः भवति, व्याघ्र इत्येव अवशिष्यते। तदा व्याघ्र पाद इति आयाति। सुसस्य क्षन्तव्य व्याघ्रपाद इत्यवस्थायां तत्र पादस्य लोपो अहस्त्यादिभ्यः, तत्र उपमानवाचकं पदं भवति व्याघ्र इति। अस्मात् परः पादशब्दः वर्तते एव, अतः अस्य लोपः भवति। प्रकृते अपि समासान्त इति विधानात् अन्त्यस्य एव अकारस्य तत्र लोपः भवति, न तु पाद इत्यत्र प्रथमस्य प वर्णस्य लोपः भवति आदेः परस्य इति परिभाषायाः उपस्थित्या। अतः अन्त्यः अल् यः वर्तते पाद इत्यत्र दकारोत्तरवर्ती अकारः तस्य एव लोपः भवति। किमवशिष्यते? व्याघ्रपाद सु प्रत्ययः भवति, तस्य लोपः भवति। प्रकृते चर्त्वेन दकारस्य तकारः लभ्यते, अतः व्याघ्रपात वावसाने इत्यनेन तत्र विकल्पेन चर्त्वं क्रियते, अतः विकल्पेन रूपद्वयं लभ्यते, व्याघ्रपात व्याघ्रपाद इति उदाहरणद्वयं लभ्यते। द्विवचने तु व्याघ्रपादौ, बहुवचने च व्याघ्रपादः इति एवं रीत्या रूपाणि भवन्ति इत्यर्थः। ज्ञायते किल? प्रत्युदाहरणं दत्तं तत्र मूले। किमुक्तम्? अहस्त्यादिभ्यः इति किम्? हस्तिपादः, कुसूलपादः। हस्तिपादौ इव पादौ यस्य सः हस्तिपादः इत्येव, न तु हस्तिपात्। कुतः? उपमानवाचकः शब्दः यदि हस्त्यादिगणे पठितः वर्तते तदा अयं लोपो न इत्यर्थः। कुसूलशब्दोऽपि तत्र पठितः, कुसूलपादौ इव पादौ यस्य सः कुसूलपादः, न तु कुसूलपात् इति। अतः प्रकृते अकारलोपप्रवृत्तिः, नाम पादशब्दे दकारोत्तरवर्ती यः अकारः तल्लोपप्रवृत्तिर्न भवति इत्यर्थः इति प्रत्युदाहरणे स्पष्टीकृतम्। एवञ्च एतावान् विशेषः पादस्य लोपो हस्त्यादिभ्यः इति प्रकृते वर्तते। अद्य वयम् एतावदेव पठिष्यामः। अग्रिमं सूत्रं पादस्य लोपविधायकम् एव आदाय अग्रिमे पाठे उपस्थिताः भवामः। एतावता अस्माकं बहुव्रीहिप्रकरणस्य 32 अयं पाठः सम्पन्नतां गतः। मङ्गलम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः मुहुः नमः।